तस्मिन् प्रतिष्ठिता रथना वा विकाराः तस्मिन्नुच्यतको सर्वमोदप्रजानां तन्मे सुरसङ्कल्पस्तु तुकारतिस्वानि वदन्मनुष्यान्मे नीयते भीसुविर्वाजिन इव यत्प्रतिष्ठं जलधिरञ्जविष्टं तन्मे मनः शिवसङ्कल्पमस्तु मा सहस्रशीलिखा पुरुषा सहस्राक्षा सहस्रपाद भूमिको सर्वस्पृहाद्यतिशतसाङ्गुलन्ना पुरुष एवेनगो सर्वञ्जभूजन्यकवाद्यम्मा उदामृतमुष्येतानो जगन्नेनाभिरोहति एतावानस्य महिमानो जायारुषपूर्वा आलोष्यपिशुवा भूतानि कृपादस्यामृतन्दिवे कृपादोर्वमुदै कुरुता पादोक्षेया भवत्पुनः ततोऽपि वन्विरामशासनानशने हरि ततोऽपि राडजायत विराजो मणिपूर्वः सजातो नद्याज्यतपश्चाद्भो निमतो पुरः तस्माज्जन्यान् सर्वभूताः सम्प्रेतं पशुष्कांशकरे भायविहारारण्याग्राम्यास्तले तस्मान्यन्यान् सर्वभूतरेचाः स्थानानि जन्मीरे संज्ञाकुटिजन्मीरे तस्माद्याजस्तस्मादाजायत तस्माद्दशमाजायत केचो भयागताः भावो हन्तिरे तस्माच्चाता अजावयः तञ्जन्यां पारे प्रौचन् गुरुकं जातमग्रतः तेन देवा अयजन्त साध्यातिदशजे चतुर्गं व्यरदुरभिधाभ्यर्पयन्न उर्गं किमस्यासीत् किं बाहुर्विवोरुपादाच्येते ब्राह्मणस्य मुखमासीत् बाहुरारण्याः कृताः पुरुषस्य वैश्याः पदव्याकुशूद्रो अजायत चन्द्रमा मनसो जातश्चक्षुः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगोचेष्णाद्यौ समवर्तता पद्भ्याको मृतिशः श्रोत्रात्तथा लोकान् अकल्पयन्न चतुर् मे नारिकालेवान्यवदन्वत वसन्तोऽस्यासीदाज्यं ग्रेक्म इदमः शारदाभिः सप्तास्यासन् परिदायस्त्रीः सप्तामस्मिताः प्रेताः देवाजिन्दन्वाना अभदन् पुरुगं पशुपादितेनाज्ञामयदन्तदेवास्तानि धर्माणि प्रथमान्यासन्नादेहनागं महिमानः स्वजन्तपूर्वे साध्याः सन्ति देवाद्याः सम्प्रेताः पृथिव्यैरासाश्च पिशुवाकर्मणाः समावर्तताग्रे तस्य तुष्टाः पीतादनुरूपमेतिदन् वर्त्यस्य देवतवादानामगरे वेदाहमेनं गुरुकं महान्तम द्वितीयवर्णं तमसः परसात तमेव पितृवादे मृत्यो वेति नान्यः पन्थाद्रियते अनाय प्रजापतिश्चरति गर्भे अन्तरजायमानो बहुला विरायते तस्य योनिं परिपश्यन्ति धीराः
ऋग्वाजो देवेभ्यः आतपतिजो देवानां पुरोहितः पूर्वजो देवेभ्यो जातो नमो रुचाय ब्राह्मणे रुचं ब्राह्मं जनयन्तो देवा अग्रे तदब्रुवन्ना तस्वैवं ब्राह्मणो प्रियात् तस्य देवा असन्वसे श्रेष्ठते लक्ष्मीश्च पत्न्या बहुरात्रे पार्श्वे नक्षत्राणि रूपमश्विनौ व्याप्तं ॐ महाशोषिषाणो प्रेमवो नवीमो वनावनः सोमचरिघनीनाम सङ्गन्दनो निमिगेकवीरः शतगोनेन अजयत्सागमिन्द्रः सङ्ग्रन्दनेन निमिघेन विष्णुना दुत्कारेण दुष्यवनेन विष्णुना तदिन्द्रेण जयता तत्साहर्वञ्जुधो नार इभुवस्ते कृष्णा स इभुवस्ते स निधन्ये विर्वासी सत्कुसृष्टा सायुधा इन्द्रो गणेन सत्कुदिष्टा चित्तो मापाबाहु सद्युगराधन्नवा प्राचीता वीरस्ता
अन्यो अन्यन्नदानन्न पितरवाणाः सम्पतन्ति कुमाराभिषिखा इव तन्न इन्द्रो बृहस्पतिरादितिः षण्मा यच्छतु पिशवाः षण्मा यच्छतु मन्माणिते कर्मणाच्छादयामि सोमस्त्वा राजामृतेनानुमस्ताम्म गुरोर्परियोर्परुणस्ते कृणोतु जयन्तम् त्वानुदेवा मदन्तु ॐ भुः ॐ भुवः ॐ स्वः ॐ नमस्ते रुद्रामण्यव उतोत इकवे नमः ॐ विराट् बृहतिवतु सौम्यं मध्वायुर्दधतीतन्यापद वाविहृतं मा पादजूतो यो अभिरक्षतन्मनः प्रजाः उमोघ पुरुषाभिराजति उष्टियं जातवेदसं देवं पहन्ति केतवः दृशे विश्वाय सूर्यं येनापावनशसा भुरञ्जन्तञ्जना अनुत्वं परुणमुष्यासि देव्यावधर्जु आगतगुरतेन सूर्यवाच मध्वाजिगो समञ्जाते तं पदनाथायं पेनश्चितरं देवानां संपदनाथा मूर्पथा विश्वाते माता श्रेष्ठतां परेखादं कुसुवर्पेदं प्रतीचीनं मृदनन्दो हसे धुनिमाशुन्यन्तमनुया सुपथसे आयं पेनश्चोदयं कृष्णीगर्भाच्योतरिचरा युरजो विमाने इमामपाकुसङ्गमे सूर्यस्याशेषुन्नप्पिवरा मातेभिरेहन्ति पितरं देवानामुदगादनेकं चक्षुं पितरस्य परुणस्याग्ने आप्राद्यावा पृथिवी अन्तरिक्षगु सूर्य आत्मा जगतस्तस्तु हर्ष आन ईडाभिपिधते सुसुप्तिपुषवानरः सविता देव एतु अभियथायुमानो मत्सरानो पिशवञ्चगति विपितरे मनीका गर्दिया कच्छप्रतराहन्नुदगा अभि सूर्य सर्वन्तदिन्द्रते पाशे तारविष्पश्वादारे शतोज्योतिक्रेदसि सूर्यं विश्वमाभासि रोचनं तत्सूर्यस्य देवतवन्तन्मायित्वं मधियार्कर्तोर्पितदग्गु सन्ध्यावार जदेदयुक्तहरितः सतस्थात्रात्रादिपासस्तानुते क्षेमसमय तन्मित्रस्य पारुणस्याभितक्षे सूर्यो रूपं क्रेणुते द्यौरूपस्ते अनन्तमन्युत्वदृश्यपासः कृष्णमन्यद्धरितः सम्भरन्ति वन्महा असि सूर्यवटाद्यमहा असि महस्ते सतो महिमा पर्ष्यतेऽर्था देवमहा असि वत्सूर्दश्रवसा महा असि सुतरा देवमहा असि मह्ना देवानामसुच्चः पुरोहितोऽभ्युज्योतिरदाभ्यं श्रायन्त इव सूर्यं विश्वेते दृश्यवक्षता वसो निजाते जनमान ओजसा प्रतिभागं नदीधिम अद्या देवा उदिता सूर्यस्यामिरग्गुहसः प्रीता हिरावद्यात तन्नो मित्रो परुणो मामहन्तामदितिः सिन्धुः पृथिवी उदद्यौः आक्षणेन रजसा प्रतमानो निवेशयन्नमृतं मृत्यं च हिरण्ययेन सवितारतेन देवो जाति
भुवनानि पश्यन्न ॐ भुः ॐ भुवः ॐ स्वः ॐ नमस्ते रुद्रमन्यव उदोत इहवे नमः बाहुयामुत ते नमः जाते रुद्रशिवा तनूरघोरा पापकाशिनि तयानस्तन्वा शन्तमया गिरिशन्ता विचादशी जामे भुङ्गिरिशन्तहस्ते विवक्षस्तवे शिवाङ्गिर्द्रतां कुर्वाहि भूषीः पुरुषं जगत शिवेन पदसत्त्वा गिरिशाच्छपदामसि यथा नः सर्पविच्चगदश्मङ्गु सुमना असत अध्यवोचदधिवक्ता प्रथमो दैव्यो वितत अनिष्ट सर्पाञ्चं भयं सर्पांश्च जातु धान्यं धराजीः परासुव असौ स्ताम्रो अरुणमुतभ्रुः सुमङ्गलः जे चैनन्दूर्द्रा अवितो दिक्षरिताः सहस्रशो वैकाभुवेद इमहे असौ यो सर्पति नीलग्रीवो विरोहितः उतैनं गोपा अर्षन्नुदहर्जः सृष्टो मृगयाति नः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मे भुगे अथो ये अस्यस्तवानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वस्त्वमुभयोरन्योच्चाम चाशले हस्त इह वः पराता भगवोपम प्रियन्धनुः कपर्दिनो पिशल्यो भाणवा उत अनेशन्स्यजा इह व आभुर्स्यनि कङ्गदिः जाते त्रिन्मे दुष्टमास्ते बभूवते धनुः तयास्मान् विश्वस्त्वमश्मया परिभुजा परिते धन्वनो हेति तस्मान् प्रेणक्तु विश्वतः अथो जयुस्तवारे अस्मन्निवेदितम् अवत्यधनुष्वक्तो सहस्राक्षसते हृदे दिशीर्दशल्यानामुखा शिवो नः सुमना भव नमस्त आयुधाय नातकाय कृष्णावे उभाभ्यामुदते नमो बाहुभ्यान्तव जन्मनि मानो महान्तमुतमानो अर्भकं मान उक्षन्तमुतमान उक्षितं मानोत्पथिः पितरं मोतमातरं मानः प्रिया सन्मोद्ररीरिकः मानस्तो मे तनये मान आयुषि मानो भोपुमानो अश्वे भूरिरिकः मानोद्भीरान्द्रभामिनोपरीरेहाभिकमन्तः नमो हिरण्यवाहवे सेनान्ये दिशांश्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः शतपिञ्जरविधीमते पथीनां पतये नमो नमो हरिकेशाय पवीतिने पुष्टानां पतये नमो नमो पुरुषाय व्याधिनिन्नानां पतये नमो नमो भवस्य हेत्यै जलतां पतये नमो नमो रुद्राय ततायिने क्षेत्राणां पतये नमो नमः सूताय हन्त्यै पनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो भुवन्तये पारिवस्कृताय उभदीनां पतये नमो नमो मन्त्रिणे पाणिकाय कक्षाणां पतये नमो नमः उच्चैर्भोखाय क्रन्दयते पतीनां पतये नमो नमः कृष्णाय तय धावते सवानां पतये नमो नमः सहमानाय निभ्याभिनः पतये नमो नमो निकञ्जिरे ककुभायस्तेनानां पतये नमो नमो निचेरवे परिचराय रण्यानां पतये
नमो नमो पंचते परिवंचते स्तयूनापतये नमो नमो निखं जिरविबुधिमते तस्कराणापतये नमो नमः श्रीकादिभ्यो जिघाद्भूषितभ्यो विश्वनाथापतये नमो नमो श्रीमद्भ्यो नक्तञ्चार्तभ्यो पेकृन्त नापतये नमः नमः शनिखेरे गिरिधराय मुलञ्चानापतये नमो नमः इकुमद्भ्यो धन्यवादिभ्यो नमो नमः आकर्वाणेभ्यः प्रतिददानेभ्यः नमो नमः विंशतिभ्यो शतभ्यो नमो नमो द्विशतिभ्यो द्विशतिभ्यो नमो नमः स्वपद्भ्यो जागृभ्यो नमो नमः शयानेभ्यः सीनेभ्यः नमो नमः तिष्ठतिभ्यो दावृभ्यो नमो नमः सभाभ्यः सभापतिभ्यो नमो नमो श्वेभ्यो श्रवतिभ्यो नमो नमः अभ्यादिनेभ्यो विविधयन्तेभ्यो नमो नमः उगणाभिस्त्रिगृहादिभ्यो नमो नमो गणेभ्यो गणपतिभ्यो नमो नमो भ्रातेभ्यो भ्रातपतिभ्यो नमो नमो कृषेभ्यो वृक्षपतिभ्यो नमो नमः पिरूपेभ्यो विश्वरूपेभ्यो नमो नमः सेनाभ्यः सेनाभ्यो नमो नमो रथभ्यो कारकेभ्यो नमो नमः क्षत्रिभ्यः सञ्ग्रहेभ्यो नमो नमो माधभ्यो अस्माकेभ्यो नमः नमस्तक्षभ्यो रथकारेभ्यो नमो नमः कुलालेभ्यः कर्मारेभ्यो नमो नमो निखादेभ्यः पुञ्जिष्टेभ्यो नमो नमः श्वनिभ्यो मृगयुभ्यो नमो नमः श्वभ्यः श्रवतिभ्यो नमो नमो भवाय च रुद्राय च नमः सर्पाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च कृप्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशयाय च शिविविष्टाय च नमो वीर्ष्टमाय चेतुमते च नमो शिवाय च पावनाय च नमो बृहते च परिकीयसे च नमो पृथाय च सविते च नमो ज्ञाय च प्रथमाय च नमः शवे च धीराय च नमः शीघ्राय च शीघ्राय च नमः ऊर्ण्याय च वसवन्याय च नमो नादेयाय च द्वित्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च मरथाय च नमो जघन्याय च बुद्ध्याय च नमः स्वभ्याय च प्रतिसच्चाय च नमो जाम्याय च क्षेम्याय च नमः श्लोक्याय च वसान्याय च नमः उपचाय च खल्याय च नमः उपन्याय च क्ष्याय च नमः श्रवाय च प्रविशवाय च नमः आशुकेनाय च शूरथाय च नमः शूराय च भवेदिने च नमो बिल्विने च कवचिने च नमो पर्णिने च परुदिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च धनन्याय च नमो विष्णवे च प्रवेशाय च नमो निखङ्गिने च बुद्धिमते च नमस्ते क्षणेखावे च युधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पत्याय च नमः कात्याय च नित्याय च नमः कुल्याय च सरस्याय च नमो नादेयाय च पैशन्ताय च नमः रूप्याय च रुप्याय च नमो पेथ्याय च तप्याय च नमो मेघ्याय च पृथ्व्याय च नमो पर्याय च वर्ग्याय च नमो पात्याय च रेम्याय च नमो पास्तव्याय
गजपासुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च रुणाय च नमः शङ्कवे च पशुपतये च नमः उग्राय च भीमाय च नमो वधाय च दूरे वधाय च नमो हन्त्रे च हनिकसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवाय च मयो भवाय च नमः शङ्कराय च महेश्वराय च नमः शिवाय च शिवतराय च नमः पाच्चाय च वाच्चाय च नमः प्रकरणगचोत्तरणाय च नमः स्थूल्याय च नमः शुभ्याय च फेम्याय च नमः सीतत्याय च प्रवास्याय च नमः किग्रुशीलाय च क्षयणाय च नमः तापत्रिणे च पुरस्तये च नमः गिरिण्याय च प्रपत्याय च नमो प्रत्याय च गोष्ठ्याय च नमस्तव्याय च गेष्याय च नमो हृदिच्छाय च निवेप्याय च नमः कात्याय च वरिष्ठाय च नमः सुत्याय च हर्त्याय च नमः पाग्भूसव्याय च रजस्याय च नमो लोप्याय च लोप्याय च नमः ऊर्ध्याय च सूर्ध्याय च नमः पर्णाय च पर्णशदाय च नमः उद्धूरमाणाय च विघ्नते च नमः आदिदते च परादिदते च नमः इदुकभ्यो धनुकृभ्यो नमो नमो वहागिरिकेभ्यो देवानागुरुहृदयेभ्यो नमो पितृपत्येभ्यो नमो पितृहृदयेभ्यो नमः आदिरेहतेभ्यः धावे अन्धस्पदे दरिद्रनीललोहित आसा प्रजानां मेधां पशूनां धीर्मारोमोचनः किञ्चन ममत इमा रुद्राय तवसे कपर्दिने क्षयद्वीर प्रभरामहे मतिः यथा श्यामसद्विपदे चतुर्पदे पुष्पं पुष्टग्रामे अस्मिन्ननातुरं जाते रुद्रशिवा तनुः शिवा पुष्पा भेदजे शिवा रुद्रस्य भेदजे तयानो मृगजीवसे परिणो रुद्रस्य हेतुप्रीडक्तु पर्जिमे तस्य दुर्मतिरघायो अवस्थिरामनोबन्धुस्तानुगुमामि त्वस्तोकाय मृड वेदुष्टम शिवतम शिवो नः सुमना भव परमे वृक्ष आयुधन्निधाय कृत्यं प्रसान आचर पिनाकं विभ्रतालय विकीर्द्रपिरोहित नमस्ते अस्तु भगवः शास्ते सहस्रगुरुहेतयो श्यामसमन्निवबन्धुताः सहस्राणि सहस्रशो बह्वोस्तव हेतयः तासामीशानो भगवः पराजेनामुभाकृते असङ्ख्याता सहस्राणि जे रुद्रा अधिभूम्याम् देखाभुसहस्रयोजने वदन्वानि तन्मसि अस्मिन् महत्यर्णवेन्तरिक्षे भवादि देखाभुसहस्रयोजने वदन्वानि तन्मसि नीलग्रीवाः शितिकण्ठादिनमूर्ध्रा उपश्रिताः देखाभुसहस्रयोजने वदन्वानि तन्मसि नीलग्रीवाः शितिकण्ठाः सर्वाः क्षमाचराः एकाद्भुसहस्रयोजने वदन्वानि तन्मसि जे प्रक्षेपुष्पपिञ्जराणि लग्रीवा विलोहिताः एकाद्भुसहस्रयोजने वदन्वानि तन्मसि जे भूतानामधिपतयो वृषिकासः कपर्दिनः एकाद्भुसहस्रयोजने वदन्वानि तन्मसि हे पदाम्पतिरक्षय ऐलवृथा आयुच्युता एकाद्भुसहस्रयोजने वदन्वानि तन्मसि जे तीर्थानि प्रचरन्ति श्रीकामस्तानि कङ्किणः एकाद्भुसहस्रयोजने वदन्वानि तन्मसि
जेने कुपि विद्यन्ते पात्रे कुपि वतो जनान्नं एका कुसहस्रयोजने वदन्वानि तन्मसि च एतावन्तश्च भूयात् कुशश्च देशोदरापितस्थिरे एका कुसहस्रयोजने वदन्वानि तन्मसि नमोऽस्तु रुद्रेभ्यो जे दिविजे खाम्बारिकामिकवः तेभ्यो दश प्राचीर्दश दक्षिण दश प्रतीचीर्दशोदीचीर्दशोद्वाः तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु ते जन्तिकमो यश्चान्वत्वेष्टितमेकां जन्मे द्रुमः नमोऽस्तु रुद्रेभ्यो जेन्तरिक्षे जेघां पात इहवः तेभ्यो दश प्राचीर्दश दक्षिण दश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु ते जन्तिकमो यश्चान्वत्वेष्टितमेकां जन्मे द्रुमः नमोऽस्तु रुद्रेभ्यो जे पृथिव्यां जे गामन्नविभवः तेभ्यो दश प्राचीर्दश दक्षिण दश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु ते जन्तिकमो यश्चान्वत्वेष्टितमेकां जन्मे द्रुमः हरिः ॐ ॐ भुवः स्वाहा ॐ पयेतमस्तनु पुत्रतः प्रजावन्तः सचेमहि एकते रुद्रभागः सासवसनां विदयते रुद्रभागः कुस्ते पशुः अवग्रहदेवश्यमदेवत्र्यम्बकम् यथानोपस्यस्वर्यथानः श्रेयस्वर्यथानो व्यवसाययात भेखजमसि भेखजङ्गवेश्वाय पुरुषय भेखजं सुखं मेघाय मेक्यम्बकं त्यजामहे सुगन्धे पुष्टिवर्धनं उत्पारुकमिव वन्दनान्त्यो वृक्षेयमृतात् त्र्यम्बकं जजामहे सुगन्धिं प्रतिवेदनम् उत्पारुकमिव वन्दनादितो वृक्षेयमामृतः एकते रुद्रावसन्ते न परो मुजवदोति अवदतन्वापि नागावसः शिवोति प्रायुखञ्जमद्गरे प्रायुखं माददेवे पुत्रायुखं मा शिवो रामास्वादिस्ते पिता नमस्ते अस्तु माहि घोषेः विवर्तयाम्यायुगेनाध्याय प्रजनाय राय स्पोकाय स्वराजास्तवाय सुवीर्चाय हरिः ॐ सुवृश्चा भीमश्चितमां तश्च धूनिश्च सा सफौषा भिगुवाच प्रक्षेपः स्वाहा अग्निगूहृदयेनाशानिगूहृदयाग्नेन पशुपतिं कृष्णहृदयेन भवञ्चक्न सत्पं मधुष्णाभ्यामीशानं मन्युरामः देवमन्तः परशुयेनो ग्रन्देवं पंशुनः पतितहनु शिङ्गेनि कोशाभ्याम् उग्रल्लोहितेनामुदरङ्गोसौ प्रत्येनामुदरङ्गौ प्रत्येनेत्रं प्रक्रीडेन मरुदो करे सत्नान् प्रमुदः भवस्य कण्ठ्यपूर्वशान्तः पाश्यं महादेवस्य दक्षर्पस्य पानिष्ठोः पाशुपदे पुरीदत लोभ्यः स्वाहा लोभ्यः स्वाहा त्वजे स्वाहा त्वजे स्वाहा लोहिताय स्वाहा लोहिताय स्वाहा मेदोभ्यः स्वाहा मेदोभ्यः स्वाहा माकुशेभ्यः स्वाहा माकुशेभ्यः स्वाहा स्नाभ्यः स्वाहा स्नाभ्यः स्वाहा स्तभ्यः स्वाहा स्तभ्यः स्वाहा मच्छभ्यः स्वाहा मच्छभ्यः स्वाहा एतसे स्वाहा पायमे स्वाहा आयासाय स्वाहा प्रायासाय स्वाहा संजा
स्वाहोध्यासाय स्वाहा शुचे स्वाहा शोचते स्वाहा शोचमानाय स्वाहा शोक स्वाहा तपसि स्वाहा तप्यते स्वाहा तप्यमानाय स्वाहा तप्ताय स्वाहा धर्माय स्वाहा विकृत्यै स्वाहा प्रायश्चित्तै स्वाहा भेदाय स्वाहा रामाय स्वाहा अंतकाय स्वाहा प्रत्यावय स्वाहा ब्रह्मणे स्वाहा ब्रह्माद्याय स्वाहा शिवेभ्यो देवेभ्यः स्वाहा त्याव पृथिवीभ्यः स्वाहा हरिः ॐ पातश्चामे प्रसवश्चामे प्रायतिश्चामे प्रसीदिश्चामे धीतिश्चामे क्रतुश्चामे स्वरश्चामे लोकश्चामे शुद्धश्चामे ज्योतिश्चामे सच्चामे जितनेन कल्पन्ताम् प्राणश्चामे पानश्चामे ज्ञानश्चामे सुश्चामे चित्तञ्चाम आधीतञ्चामे पाश्चामे माश्चामे चक्षुश्चामे श्रोत्रञ्चामे चक्षुश्चामे बलञ्चामे जितनेन कल्पन्ताम् ओजश्चामे साश्चाम आत्माश्चामे तनुश्चामे शर्मचामे परमचामे गामिचामे स्थिरचामे परोगुखिचामे शरीरादिचाम आयुष्चामे जराचामे जितनेन कल्पन्ताम् चैष्ठ्यञ्चाम आधिपत्यञ्चामे मन्युश्चामे भामश्चामे पश्चामे पश्चामे क्षेमाचामे महिमाचामे परिमाचामे प्रतिमाचामे परिहिमाचामे द्राघिमाचामे वृद्धञ्चामे वृद्धिश्चामे जितनेन कल्पन्ताम् श्रियञ्चामे श्रद्धाचामे गागच्चामे धनञ्चामे विश्वञ्चामे माचामे क्रीडाचामे मोदश्चामे जातञ्चामे जान्यमाणञ्चामे सूक्तञ्चामे सुकृतञ्चामे जितनेन कल्पन्ताम् एतञ्चामे मृतञ्चामे क्ष्मञ्चामे नामयश्चामे जीवातुश्चामे दीर्घा कृतवञ्चामे नामितरञ्चामे भयञ्चामे सुखञ्चामे शयनञ्चामे सुखाश्चामे सुदिनञ्चामे जितनेन कल्पन्ताम् दत्ताचामे दत्ताचामे क्षेमश्चामे तेतिश्चामे पिशवञ्चामे माश्चामे संविच्चामे ज्ञात्रंसोश्चामे प्रसोश्चामे सीरञ्चामे लायश्चामे जितनेन कल्पन्ताम् शञ्चामे मायुश्चामे प्रियञ्चामे नुकामश्चामे कामश्चामे सौमानसश्चामे भगश्चामे त्रावेणश्चामे भद्रञ्चामे श्रेयश्चामे वासीयश्चामे दासश्चामे जितनेन कल्पन्ताम् उच्चामे सूत्रिताचामे पायश्चामे तदश्चामे प्रेतञ्चामे मधुचामे शक्तिश्चामे सपेतिश्चामे त्रिगिश्चामे पुष्टिश्चामे चैत्र्यञ्चाम और्ध्रियञ्चामे जितनेन कल्पन्ताम् रायश्चामे रायश्चामे पुष्टञ्चामे पुष्टिश्चामे विभुजामे प्रभुजामे पूर्णञ्चामे पूर्णतरञ्चामे गुयवञ्चामे क्षीयचामे नञ्चामे दुश्चामे जितनेन कल्पन्ताम् भित्तञ्चामे वेद्यञ्चामे भूतञ्चामे काव्यञ्चामे सुगञ्चामे सुपतियञ्चाम ऋद्धञ्चाम ऋद्धिश्चामे कृत्तञ्चामे कृत्तिश्चामे उमतिश्चामे सुमतिश्चामे जितनेन कल्पन्ताम् प्रीहयश्चामे गवाश्चामे माखाश्चामे शीलाश्चामे मुद्गाश्चामे खल्वाश्चामे प्रियङ्गाश्चामे श्यामाकाशमे नीवाराश्चमे गोधूमाश्चमे मसूराक्षमे जितनेन कल्पन्ताम्
अस्माचामे मृत्तिकाचामे गिरयश्चामे पर्वताश्चामे शिखताश्चामे पर्वतयश्चामे हिरण्यंचामे यशश्चामे श्यामंचामे लोहंचामे शेषंचामे त्राकुचामे जितने नागल्पन्ताम अग्निश्चाम आपश्चामे पेरुदश्चाम ओकादयश्चामे कृष्णापच्याश्चामे ग्राव्याश्चामे पाशव आरण्याश्चामे विद्दंचामे पेष्टिश्चामे भूतश्चामे भूतिश्चामे जितने नागल्पन्ताम पासुसामे पासुदिश्चामे कर्मचामे सतिश्चामे तश्चाम एमश्चाम विद्याचामे गातिश्चामे जितने नागल्पन्ताम अग्निश्चाम इंद्रश्चामे सोमनश्चाम इंद्रश्चामे साविताचाम इंद्रश्चामे सरस्वती चाम इंद्रश्चामे ओघाचाम इंद्रश्चामे बृहस्पतिश्चाम इंद्रश्चामे जितने नागल्पन्ताम पितरश्चाम इंद्रश्चामे वरुणश्चाम इंद्रश्चामे धाताचाम इंद्रश्चामे विश्वेचामे देवा इंद्रश्चामे जितने नागल्पन्ताम पृथिवीचाम इंद्रश्चामे तारिक्षंचाम इंद्रश्चामे द्यौश्चाम इंद्रश्चामे समाश्चाम इंद्रश्चामे विश्राणुश्चाम इंद्रश्चामे विश्वश्चाम इंद्रश्चामे जितने नागल्पन्ताम अग्निशुश्चामे रश्मिश्चामे दामिश्चामे दीपतिश्चाम उपाकुश्चामे कर्चामश्चाम ऐन्द्रवायवश्चामे मैत्रा वरुणश्च आश्विनश्चामे प्रदीपस्थानश्चामे सुगश्चामे मन्थेचामे जितने नागल्पन्ताम वैश्वदेवश्चामे ध्रुवश्चामे वैश्वानरश्चाम ऐन्द्रानश्चामे महावैश्वदेवश्चामे केवलश्चामे सावित्रश्चामे सारस्वश्चाम पाग्ने वातश्चामे आर्योदनश्चामे जितने नागल्पन्ताम सुदश्चामे दमाश्चामे पायव्यानिचामे दोलकलशश्चामे चामे दिखवणे चामे भूतश्चामे आदवनीयाश्चामे वेदिश्चामे वारिश्चामे वृदिश्चामे स्वकश्चामे जितने नागल्पन्ताम अग्निश्चामे धर्मचामे ऋगश्चामे सूचिश्चामे प्राणश्चामे पृथिवीचामे दिदश्चामे दितिश्चामे द्यौश्चामे गोलायाः स्वरयो दिशश्चामे जितने नागल्पन्ताम प्रेतञ्चामे ऋतञ्चामे तरिश्चामे संवत्सरे होरात्रे उरुत्पष्टे बेहद्रतञ्चरे जितने नागल्पन्ताम एकाचामे त्रश्चामे दुस्रश्चामे पंचाचामे सप्तचामे नवचामे एकादशतमे त्रयोदशतमे पंचदशतमे सप्तदशतमे नवदशतमे एकाविंशतिष्ठमे त्रयोविंशतिष्ठमे पंचविंशतिष्ठमे सप्तविंशतिष्ठमे नवविंशतिष्ठमे एकत्रिंशतिष्ठमे त्रयस्त्रिंशतिष्ठमे जितने नागल्पन्ताम दशमे ष्टौचामे द्वादशतमे षोडशतमे विंशतिष्ठमे चतुर्विंशतिष्ठमे ष्टाविंशतिष्ठमे द्वात्रिंशतिष्ठमे कत्रिंशतिष्ठमे चतुर्विंशतिष्ठमे चतुर्विंशतिष्ठमे कल्पन्ताम नाविष्यामे त्रयविष्यामे द्वितीयवाक्षामे द्वितीयौवेचामे पंचावीतमे त्रिविष्यामे तुर्जवाचामे तुर्जौहेचामे जितने नागल्पन्ताम पष्टवाचामे पष्टौहेचाम उक्षाचामे पशाचामे एकवश्यामे
नौषमेधे पुष्टमेधेन कल्पन्ताम् भागाय स्वाहा प्रसवाय स्वाहा बीजाय स्वाहा रतवे स्वाहा पसवे स्वाहा पतये स्वाहा नेमुक्ताय स्वाहा मुक्ताय पैनकोशिनाय स्वाहा पिनकोशिन आञ्चाय स्वाहाञ्चाय भुवनाय स्वाहा भुवस्य पतये स्वाहा अधिपतये स्वाहा प्रजापतये स्वाहा इदन्ते रामदाय जीवना ऊर्जे त्वा दृष्टे त्वा प्रजानां त्वा जीवत्याय आयुर्जनेन कल्पतां प्राणोर्जनेन कल्पतां चक्षुर्जनेन कल्पतां सुरञ्जनेन कल्पतां पाकजनेन कल्पतां मनोर्जनेन कल्पतां आत्मार्जनेन कल्पतां ब्रह्मार्जनेन कल्पतां ज्योतिर्जनेन कल्पतां विष्णुर्जनेन कल्पतां कृष्णर्जनेन कल्पतां युधमेर्जनेन कल्पतां स्तोमश्चादुश्चारिच सामच बृहच्च धन्तरञ्च सुर्देवा आगमामृता अभूम प्रजापते प्रजा अभूम ओम ऋचं प्राचं प्रपद्ये मनोजायुः प्रपद्ये प्राणं प्रपद्ये चक्षुः श्रोत्रं प्रपद्ये भागोजः सहोजो मयि प्राणापानो जन्मे चित्रं चक्षुः वेदस्य मनसो वाति तृणं बृहस्पतिर्मे तद्ददातु षण्णो भवतु गुणस्य बृहस्पतिः भूर्भुवः स्वः कया नक्षत्र आभुवदूते सदा वृतः सखा कया सचिष्टाया प्रेता कस्त्वा सत्यो मदानामग्गोरिष्टो मत्सन्द्रसः क्रीडाचिदा रुजे पशु अभिगुणः सखे नाम विताचरिक्रीणाम् शतं भवास्यो देवी कयास्त्वन्न ऊत्यां प्रबन्धसे प्रेखन्न कयास्तो तृतीय आवरः इन्द्रो सुष्य राजते षण्णो अस्मद्विपदे षण्चतुर्पदे षण्णो मित्रः सम्परुणः षण्णो भवत्युर्जमः षण्ण इन्द्रो बृहस्पतिरनिशि विष्णुरुक्रमः षण्णः पादः भवता कुसन्नस्तवतु शोचा षण्णः कनकदेवः पर्जन्यो अभिवर्गतु अहानिशं भवन्तु न शकुरात्रे प्रतिदीयताम् षण्ण इन्द्राग्नि भवतामवोभे षण्ण इन्द्रावरुणरातव्य षण्ण इन्द्रापूर्वणपादसातौ सुमिताय संजोः षण्णो देवी अविषय आपो भवन्तु पीतये संजोरविश्रवन्तु न स्योरा पृथिविनो भवानुक्षरा निवेशनि गच्छानः सम्मसुप्रथाः आपो हिष्ठामयो भुवस्तान ऊर्जे ददातन महेरणाय चक्षसे जोगः शिवतमो यस्य भाजयति हनः उषतीरिव मातरः स्मारङ्गनामो शिक्षयाय दिन्वत आपो जनयथा सनः यौः शान्तिरन्तरिक्षो पृथिवी शान्तिरापः शान्तिरोकदया शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वतो शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेव हृदे त्रिकुहमामित्रस्य मा चक्षुषा सर्वाणि भूतानि समीक्षन्ताम् मित्रस्य चक्षुषा सर्वाणि भूतानि समीक्ष्य मित्रस्य चक्षुषा समीक्षामः हृदे त्रिकुहमाच्योक्ते सन्दृशिदेव्या सञ्च्योक्ते सन्दृशिदेव्या सम्म नमस्ते हरसे सोचिके नमस्ते चतुर्चिके अन्यास्ते अस्मत्तापन्तु हेतयः पावको अस्मभ्यग्नो शिरो भव नमस्ते अस्तु प्रियोते नमस्ते स्तनयज्ञवे नमस्ते भगवन्नस्तु जातः स्वाहा समीहसे जातो यतः समीहसे ततो नो अभयं कुरु षण्णः गुरुप्रजाभ्यो भयन्नः पशुभ्यः सुमित्रियान्न आपदोकदया सन्तु दुर्मित्रियास्मै सन्तु जोस्मान् द्वेष्टिदन्त भयन्तिग्मा तक्षुदेवाहितं पुरस्ताच्छुकरं चरन् पुष्येम शरदः शतं जीवेम शरदः
शतकु शृणुयाम शरदः शतं प्रब्रवाम शरदः शतमदीनाः श्याम शरदः शतं भूयश्च शरदः सतात ओम सुस्ति न इंद्रो वृत्रश्रवाः सुस्ति नः पूर्वा पुष्पवेदाः सुस्तिरुस्तार्क्ष्यो अरिष्टनेमिः सुस्ति नो बृहस्पतिर्दधातु ओम पायः पृथिव्यां पाय ओपदेमुपयो दिव्यन्तरिक्षे पयोधाः बृहस्पतिः प्रदिशः संस्तु मह्यं विष्णोरराटमसि विष्णोः स्मृतेस्तौ विष्णोः सूरसि विष्णोर्गुरुः वैष्णवमसि विष्णवे अग्निदेवता पादो देवता सूर्यो देवता चंद्रमा देवता प्रसवो देवता रुद्रा देवता या देवता मरुतो देवता पुष्पे देवा देवता बृहस्पति देवतेन्द्रो देवता वरुणो देवता ओम सत्यो जाता प्रपद्यामि सत्यो जाता वै नमः वै वै ओम भागवते नमः नमस्ते घोरेभ्यो घोरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते रुद्रूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानां ईश्वरः सर्वभूतानां ब्रह्माधिपतिः प्रणवो शिवो मां शिवो नामादिते पिता नमस्ते अस्तु मामाय पूजे निवर्तकाम्याभ्युखे नाद्याय प्रजनाय स्फोकाय सुप्रजास्तवाय सुवेजाय विश्वानि देव सवितदुरितानि परासुवा भद्रं तन्न आसुवा द्यौः शान्तिरन्तरिक्षं शान्ति पृथिवी शान्तिरापः शान्तिरोपदयः शान्तिः विश्वे देवाः शान्ति ब्रह्म शान्ति सर्वभू शान्ति शान्तिरेव शान्तिः सामा शान्तिरेधि ओम सर्वे कामये कम्पेदानां गुरुसुलिंसां सर्वे कामयानां गुणाविकेच्छति ओम शान्ति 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 शान्तिर्भवतु सर्वारिष्ट शान्तिर्भवतु तदरेको सविमन्तरादो विश्वे देवास इहमादयन्तामो प्रतिष्ठा सविधाजनानां प्रतिहेर्विवायते मुखासम्मद्वा इव प्रभयामुचिहाना प्रभानवः श्रद्धेनागमच्छासि स्वाहा ओम मरुन्मानिने पद्मनाच्छादयामि सोमस्वाराजामृते ओम पूर्धानन्दिवो अरविन्द ओम परमाणि में पद्मनाच्छादयामि सोमस्वाराजामृतेनानुवस्तात्मा उरोत्परे और वरुणस्ते गृणोतु जयन्तन्त्वानुदेवा वदन्तु कवचाय ओम विश्वदशक्षोरुदं विश्वादो मुको विश्वादो तावरुदं विश्वास्पाद संभाव्यान्तमदि संपत्रे जावा भूमि जनयन् देवदेवः नित्यत्रायोषट ओम मानस्तो केतनये मान आयुति मानो भोगमानो विश्वे पुरीलिका मानो पीरान्द्रभामिनो परीरिषभिमन्तः सदुर्वं वामहे ओम अस्त्राय फट जाये नित्यं महेशं निजिनिभं चारुदत्तावतंसं रत्नाकलोज्ज्वलाङ्गं परशुकृताभीर्यस्तं प्रसन्नं ब्रह्मासीनं समन्तास्तुतममरगणैर्व्याघ्र विश्वाख्यं विश्ववन्द्यं निखिलमयहरं पञ्चवक्त्रं त्रिनेत्रं